भुवनेश्वरी पञ्चकं प्रातः स्मरामि भुवनासु विशालबालं माणिक्यमौलिलसितं सुसुधां सुकन्दं मन्दस्मितं सुमधुरं करुणाकटाक्षं ताम्बूलपूरितमुखं श्रुतिकुन्दले च प्रातः स्मरामि भुवनागलशोभिमालां वक्षः श्रियं ललिततुङ्गपयोधरालीं संविद्धटञ्जदतीं कमलं कराभ्यां खञ्जासनां भगवतीं भुवनेश्वरीं तां प्रातः स्मरामि भुवनापतपारिजातं रत्नौघनिर्मितघटे घटितास्पदञ्च योगञ्च भोगममितं निजसेवकेभ्यो वाञ्छादिकं किल ददानमनन्तपारं प्रातः स्तुवे भुवनपालन केलिलोलां ब्रह्मेन्द्रदेवगणवन्दितपादपीठं बालार्कबिम्बासमशोणितशोभिताङ्गीं बिन्द्वात्मिकां कलितकामकलाविलासं प्रातर्भजामि भुवने तव नामरूपं भक्तातिनाशनपरं परमामृतं च ह्रीङ्कारमन्त्रमननी जननी भवानी भद्रा विभाभयहरी भुवनेश्वरीति यः श्लोकपञ्चकमिदं स्मरति प्रभाते भूतिप्रदं भयहरं भुवनाम्बिकायाः तस्मै ददाति भुवना सुतरां प्रसन्ना सिद्धं मनोः स्वपद पद्मसमाश्रयञ्च।